जनक उवाच अहो निरञ्जनः शान्तो बोधोऽहं प्रकृतेः परः एतावन्तमहं कालं मोहेनैव विडम्बितः यथा प्रकाशयाम्येकः देहमेनं तथा जगत् अतो मम जगत्सर्वम् अथवा न च किञ्चन सशरीरमहो विश्वं परित्यज्य मयाधुना कुतश्चित् कौशलादेव परमात्मा विलोक्यते यथा न तोयतो भिन्नाः तरङ्गाभ्येन बुद्बुदाः आत्मनो न तथा भिन्नं विश्वमात्मविनिर्गतम् तन्तुमात्रो भवेदेव पटो यद्वद्विचारितः आत्मतन्मात्रमेवेदं तद्वद्विश्वं विचारितम् यथैवेक्षुरसे क्लृप्ता तेन व्याप्तैव शर्करा तथा विश्वं मयि क्लृप्तं मया व्याप्तं निरन्तरम् आत्मा ज्ञानात् जगद्भाति आत्मज्ञानान्न भासते ऋज्वज्ञानादहिर्भाति तज्ज्ञानात् भासते नहि प्रकाशो मे निजं रूपं नातिरिक्तोऽस्म्यहं ततः यदा प्रकाशते विश्वं तदाहं भासते बहि अहो विकल्पितं विश्वम् अज्ञानान्मयि भासते रूप्यं शुक्तौ फणीरज्जौ वारिसूर्यकरे यथा मत्तो विनिर्गतं विश्वं मय्येव लयमिष्यति हृदि कुम्भो जले वीचिः कनके कटकं यथा अहो अहं नमो मह्यं विनाशो यस्य नास्ति मे ब्रह्मादिस्तम्भपर्यन्तं जगन्नाशेऽपि तिष्ठतः अहो अहं नमो मह्यं एकोऽहं देहवानपि क्वचिन्न गन्ता नागन्ता याप्य विश्वमवस्थितः अहो अहं नमो मह्यं दक्षो नास्तीह मत्समः असंस्पृश्य शरीरेण येन विश्वं चिरं धृतम् अहो अहं नमो मह्यं यस्य मे नास्ति किञ्चन अथवा यस्य मे सर्वं यद्वाङ्मनसगोचरं ज्ञानं ज्ञेयं तथा ज्ञाता श्रुतयं नास्ति वास्तवम् अज्ञानात् भाति यत्रेदं शोकमस्मि निरञ्जनः द्वैतमूलमहो दुःखं नान्यत्तस्यास्ति भेषजं दृश्यमेतन्मृषा सर्वम् एकोऽहं छिद्रसोमलः बोधमात्रोऽहमज्ञानात् उपाधिः कल्पितो मया एवं विमृशतो नित्यं निर्विकल्पे स्थितिर्मम न मे बन्धोऽस्ति मोक्षो वा
भ्रान्तिशान्ता निराश्रया अहो मयि स्थितं विश्वं वस्तुतो न मयि स्थितम् सशरीरमिदं विश्वं न किञ्चिदिति निश्चितं शुद्धचिन्मात्र आत्मा च तत्कस्मिन् कल्पनाधुना शरीरं स्वर्गनरकौ बन्धमोक्षौ भयं तथा कल्पना मात्रमेवैतत् किं मे कार्यं चिदात्मनः अहो जनसमूहेऽपि न द्वैतं पश्यतो मम अरण्यमिव संवृत्तं क्वरतिं करवाण्यहम् नाहं देहो न मे देहो जीवो नाहमहं हि चित् अयमेव हि ते बन्धः आसीद्यां जीविते स्पृहा अहो भुवनकल्लोलैः विचित्रैर्द्राक्समुत्थितं मय्यनन्तमहाम्बोधौ चित्तवाते समुद्यते मय्यनन्तमहाम्बोधौ चित्तवाते प्रशाम्यति अभाग्याज्जीववणिजो जगत्पोतो विनश्वरः मय्यनन्तमहाम्बोधौ आश्चर्यं जीववीचयः उद्यन्ति घ्नन्ति खेलन्ति प्रविशन्ति स्वभावतः।